श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रणं वन्दे रम्यजामातरं मुनिं यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्तरितराणि तृणाय मेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। अस्मद्गुरुभ्यो नमः, अस्मत्परमगुरुभ्यो नमः, अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। अशेषचिदचिद्वस्तुशेषिणे शेषशायिने निर्मलानन्दकल्याणनिधये विष्णवे नमः। परं ब्रह्मैवाज्ञं भ्रमपरिगतं संसरजत्परोपाध्यालीढं विवशमशुभस्यास्पदमिति श्रुतिन्यायावेदं जगति मोहनमिदं तमो येनापास्तं स हि विजयते यामुनमुनिः। ॐ श्रीमद्वेदार्थसंग्रहे क्रमप्राप्तः एकचत्वारिंशः वर्गः। तत्र जीवः परमपुरुषस्य शरीरं यदि चेत् तर्हि तस्य संसारस्य प्रपञ्चे स्थितेः आवश्यकता का? जीवोऽपि परमपुरुषस्य शरीरमेव खलु, तर्हि तत्कृते संसरणं किमर्थम्? प्रपञ्चे सुखदुःखाद्यनुभवपुरस्सरं योऽयं संसारः तत्कृते भवति, तत्र हेतुः कः? यदि संसरणमेवं भवति तर्हि तादृशस्य संसारस्य स्वरूपं किम्? एतस्मात् संसारात् निवृत्तो भवितुं मोक्षं च अवाप्तुं तत्र हेतुः कः भवति इति च जिज्ञासायां सत्यां पुनरुपपादयति स्वयमेव। अत्रेदं सर्वशास्त्रहृदयम्। अत्र एतस्मिन् विषये सर्वशास्त्रस्य हृदयं, सर्वशास्त्रस्य सारः एतादृशः। शरीरात्मभावेन सम्बन्धे सत्यपि शरीररूपेण विद्यमानः अयं जीवः संसारं प्राप्नोति स्वीय अनाद्यविद्यासञ्चित कर्मप्रवाहस्य आधारेण, पुनश्च परमपुरुषस्य साक्षात्कारेण तटिदिव विद्युदिव इत्याद्युक्तरीत्या परमपुरुषञ्च साक्षात्कृत्य दर्शनं कृत्वा दर्शन समानाकारं तत्तादृशम् उपासनस्य फलं प्राप्य एषः मुक्तो भवति। एतस्मिन् विषये सर्वेषां च शास्त्राणां हृदयम् अन्तर्निहितः अर्थविशेषः समानः वर्तते इति तदिदानीम् उपपाद्य दर्शयति। अत्रेदं सर्वशास्त्रहितं हृदयं जीवात्मानः स्वयमसङ्कुचित अपरिच्छिन्न निर्मलज्ञानस्वरूपाः स्वरूपाः सन्तः कर्मरूप अविद्यावेष्टितास्तत्तत्कर्मानुरूपज्ञानसङ्कोचमापन्नाः ब्रह्मादिस्तम्भपर्यन्त विविधविचित्रदेहेषु प्रविष्टास्तत्तद्देहोचितलब्धज्ञानप्रधराः तत्तद्देहात्माभिमानिनः
तदुचितकर्माणि कुर्वाणाः तदनुगुण सुखदुःखोपभोगरूपसंसारप्रवाहं प्रतिपद्यन्ते एतेषां संसारमोचनं भगवत्प्रपत्तिमन्तरेण नोपपद्यत इति। जीवात्मानः स्वयम् असंकुचित अपरिच्छिन्न निर्मलज्ञानस्वरूपाः। आत्मनः स्वरूपं किं? ज्ञानं, प्रकाशः। ज्ञानस्य प्रकाशस्य संकोचः अपि नास्ति। असंकुचित निर्मलज्ञानस्वरूपाः इमे आत्मानः। आत्मनः स्वरूपं किमिति चेत् असंकुचितं ज्ञानं, संकोचः एव न भवति तस्य। संपूर्णरूपेण समस्तमपि ज्ञातुं शक्नोति, तत्तादृशं ज्ञानम् अस्य। एवञ्च मलसम्बन्धोऽपि नास्ति। दोष असंस्पृष्टज्ञानस्वरूपः अयम्। यथा परमपुरुषः ज्ञानस्वरूपः, तथा अयं परमपुरुषस्य शरीररूपेण विद्यमानः जीवः, तस्यापि स्वरूपं ज्ञानमेव। तदीयमपि ज्ञानम् असंकुचितमेव, मलरहितमेव। तथापि एतेषां जीवानां ज्ञाने संकोचादिकं कथं भवति तद्वक्ति। कर्मरूप अविद्या, अविद्यया वेष्टिताः भवन्ति, कर्मणा वेष्टिताः भवन्ति। कर्म संस्पर्शेन तत्कर्म अनाद्यविद्या संचितं। कीदृशं तत्कर्म? पुण्यपापरूपं कर्म। तत्तादृशं पुण्यपापरूपं कर्म प्रवाहरूपेण भवति। तादृश प्रवाहरूपेण प्राप्त अनाद्यविद्यारूप कर्म प्रवाहेण एतेषां ज्ञानं जीवानां समेषां ज्ञानं संकोचं प्राप्नोति। संकोचं प्राप्तम् अतः कामक्रोधमोहादयः दोषाः, तदाधारेण अस्माकं मोहानुगुणं कामक्रोधाद्यनुगुणं वयं विभिन्नयोन्यादिकं प्राप्नुमः। अस्मत्प्रवृत्त्यनुगुणं जन्मादिकं प्राप्नुमः। तत् कीदृशं जन्म? ब्रह्मादिस्तम्भपर्यन्तजन्म। देवतिर्यं मनुष्यस्थावरादिरूपं जन्म। अस्मत्कृते विविध विचित्रदेहेषु प्रवेशः। कुत्रचित् कृमिकीटादिषु, कुत्रचित् प्राण्यादिषु, तिर्यग्जन्तुषु, मनुष्येषु, देवेषु, कुत्रचित् अचेतनरूपेण विद्यमानेषु अस्माकं प्रवेशः। स्थावरादिषु प्रवेशः। वृक्षतरुगुल्मादिषु तृणादिषु च प्रवेशः। एवं रूपेण अस्माकं प्रवेशः भवति। ब्रह्मादिस्तम्भपर्यन्त विचित्रदेहेषु प्रविष्टाः सन्तः तत्तद्देहोचित पुण्यकर्मादिकम् अनुभवामः, पापकर्मादिकम् अनुभवामः। तत्तद्देहोचित ज्ञानप्रसराः
स्तंभादिरूपेण स्थावरादिरूपेण जन्म इति चेत् तत्र ज्ञानप्रसरः एव न भवति। पूर्णरूपेण सुप्तं ज्ञानम्। प्राण्यादिषु कीटादिषु यावत् ज्ञानप्रसरः तावदेव। वृक्षादिषु किञ्चित् अवस्थाविशेषेण वृद्धिह्रासादिकमपि भौतिकशरीरे भवति। तद्रीत्या अवस्थानम्। मनुष्यदेहे प्रविश्य तदनुगुण पुण्य पाप कर्मादीनाम् अनुभवः। देवशरीरश्चेत् तदनुगुणत्वेन रूपेण। अतः तत्तद्देहे प्रवेशं कृत्वा देहोचितलब्धज्ञानप्रसराः तत्तद्देहे अभिमानमपि प्राप्नुमः। कीटशरीरे कीटशरीराभिमानं, जन्तुशरीरे जन्तुशरीराभिमानं, तिर्यग्जन्तुषु प्राण्यादिषु तत्तद्देहेषु व्याघ्र मृगादिषु तत्तद्देहाभिमानं, मनुष्यशरीरे ब्राह्मण क्षत्रिय वैश्य शूद्राणि रूपे शूद्रादिरूपेण जनिं प्राप्य तत्तद्देहात्माभिमानं, देवयोनिषु प्रविश्य देवशरीरेषु देहात्माभिमानम्। अतः देहात्माभिमानिनः तत्तद्देहात्माभिमानिनः तत्तद्देहोचितकर्माणि कुर्मः। तत्तद्देहे तत्तद्देहोचितं कर्म। पाषाणोचितं कर्म पाषाणादिषु केवलम् एकस्मिन् स्थाने असंख्यवर्षपर्यन्तं पतनं। स्तम्भादिरूपेणापि एवमेव। वृक्षतरुगुल्मादिरूपेण, पर्वतादिरूपेण, महीधरादिरूपेण, समुद्रादिरूपेण, प्राण्यादिरूपेणापि तदुचितकर्म तदनुगुण सुख दुःखादि अनुभवः। स्थावरादिषु सुख दुःखादि अनुभवः अपि न भवति। यतोहि देहः अपेक्षितः। इन्द्रियाद्यवस्थानम् आश्रयरूपेण स्थानमपेक्षितम्। तदानीमेव सुखदुःखाद्यनुभवः। अतः तदनुगुणसुखदुःखोपभोगः तत्तच्छरीरेषु तदनुगुणत्वेन रूपेण सुखदुःखोपभोगः। अस्माभिः कृतः कर्मानुगुण प्रविष्ट शरीर देहानुगुण शरीरानुगुण सुख दुःख अनुभवः। देवसुखं मनुष्यदेहे न प्राप्नोति। तदर्थं देवशरीरमेव अवाप्तव्यम्। पाषाणसुखं मानवदेहे न अवाप्तुं शक्नोति। तदर्थं पाषाणदेहः एव अवाप्तव्यः। वृक्षशरीरगत सुखदुःखादिकं वृक्षशरीरमवाप्यैव अवाप्नोति। तद्विना तत्तादृशः अनुभवः अपि न भवति। अतः तत्तादृशरूप सुखदुःख अनुभवरूपभोगं सुखानुभवः दुःखानुभवो वा तादृशरूपेण संसारस्य प्रवाहः पुनरपि जननं पुनरपि मरणम् इत्याद्युक्तरीत्या संसारचक्रे एव यावत् करोति तावदनुभुङ्क्ते यावत् करोति तावदनुभुङ्क्ते। अतः पुण्यपापरूपकर्मणः प्रवाहरूपेण विद्यमानत्वात् एतस्य जनिः मरणमपि प्रवाहरूपेण भवति। तादृश सुखदुःखानुभवरूप
प्रवाहः यो वर्तते स एव संसारः। एतादृशस्य संसारस्य प्रवाहस्य प्राप्तिः एतस्य जीवस्य कृते भवति। अयं तु शरीरी परमपुरुषः अनेन केनापि प्रवाहेण संस्पृष्टः अपि न भवति। असंस्पृष्टस्य तस्य परमपुरुषस्य सहैव विद्यमानस्य संसारभोगमनुभावयतः साक्षिरूपेण विद्यमानस्य सर्वदा अस्माभिः सहैव सर्वस्वरूपेण विद्यमानस्य तस्य साक्षात्कारेण तस्य प्रपदनेन तच्छरणागत्या तच्छरणवरणेन एतस्य जीवस्य कृते संसारात् मोक्षः नाम जन्म मरण रूप चक्रात् विमुक्तिः। सुख दुःख अनुभव भोग रूप संसार चक्रात् विमुक्तिः तच्छरणवरणेनैव तत्प्रपत्या एव इति तु सर्वेपि शास्त्रकाराः स्वीयं हृदयं स्वीय शास्त्रस्य सारं प्रकाशयन्ति। तत्र तु शास्त्राधिकारिणां मध्ये शास्त्रप्रवर्तकानां मध्ये विप्रतिपत्तिर्नास्ति। अयं संसारः संसारे जीवस्य प्रवेशः प्रविष्टस्य तस्य आत्मतत्त्वज्ञानेन आत्मतत्त्वसाक्षात्कारेण तच्छरणवरणेन मोक्षः इति तु सर्वशास्त्रहृदयम्। अतः स्पष्टयन्ति एतेषां जीवानाम् एवं रूपेण सुख दुःख भागिनां संसारमोचनं तावत् भगवत्प्रपत्तिमन्तरेण नोपपद्यते। भगवत्प्रपदनमन्तरेण नोपपद्यते। तदेव तत्र अन्तिमं साधनम् इति च स्पष्टम् अत्र प्रतिपाद्य तमेव अर्थं पुनः विशदयति। तदर्थं तत्प्रपत्तिमन्तरेण अस्मत्कृते मोक्षो नास्ति तर्हि तदर्थं किं कर्तव्यम्? प्रथममेषां देवादिभेदरहितज्ञानैकाकारतया सर्वेषां साम्यं प्रतिपाद्य तस्यापि स्वरूपस्य भगवच्छेषतैकस्वरूपरूपैकरसतया भगवदात्मकताम् अपि प्रतिपाद्य भगवत्स्वरूपं च हेयप्रत्यनीककल्याणैकतानतया सकलेतरविसजातीयम् अनवधिकातिशया संख्यायकल्याणगुणगणालयम् ससंकल्पप्रवृत्तम् असमस्त ससंकल्पप्रवृत्त समस्तचिरचिद्वस्तुजाततया सर्वस्यात्मभूतं प्रतिपाद्य तदुपासनं साङ्गं तत्प्रापकं प्रतिपादयन्ति शास्त्राणि। भगवत्प्रतिपत्तिमन्तरेण नोपपद्यते इति चेत् अन्येषु मार्गेषु नोपपद्यते इति वा? भगवत्प्रतिपत्तिमन्तरेण नोपपद्यते विना अन्तरेण चेत् विना इत्यर्थः। भगवत्प्रतिपत्तिं प्रपत्तिं विना न उपलभ्यते न उपपद्यते।
भगवत् प्रपत्तिः एव तत्र साधनं, शरणागतिः एव साधनं। भगवतः आश्रयणं विना अन्या गतिः नास्ति। अतः तस्य परमपुरुषस्य आश्रयणार्थमेव काचन विधिः संप्रदाये समागतः, सा एव विधिः समाश्रयण विधिः, प्रपत्ति विधिः, भगवत्प्राप्ति विधिः। अतः विधानेन तं प्रतिपद्य एव मोक्षमधिगन्तुं शक्नोति इत्यभिप्रायेण तत्समाश्रयण प्रकारः अपि आचार्यैः श्रीपाञ्चरात्रोक्त विधानेन अस्मत्कृते अनुगृह्य तां परम्परामपि पूर्णरूपेण परिरक्षणार्थं 74 पीठानपि समायोज्य, तेपि जानीयुः एव अग्रिमेषु सहस्राधिकेषु वर्षेषु कानिचन पीठान्यपि कदाचित् गच्छेयुः। यथा कथमपि सर्वत्र एतेषां पारंपरिकाणाम् आचार्याणां सम्बन्धेन परमपुरुषस्य शरणवरण विधानविशेषः कश्चन परिरक्षितः भवेत्, येन भुवि विद्यमानानां च सर्वेषां जनसामान्यानां कृतेपि पूर्णरूपेण अनुग्रहविशेषः समुपलब्धः भवेत् इत्यर्थः। तदर्थं प्रथममेषां उक्तस्यैव अर्थस्य स्पष्टीकरणं करोति। तादृश मोक्षस्य अवाप्त्यर्थमेव तादृश जीवानाम् एतादृशरूपेण स्वरूपं भवति। ते जीवाः अनाद्यविद्यासञ्चितप्रवाहेण पुण्यपापप्रवाहेण विविध शरीरादिकम् अवाप्य तदनुगुण सुखदुःखादि भोगं प्राप्नुवन्ति। एते तु स्वात्मानं परमपुरुषं तावत्पर्यन्तं न जानीयुः यावत्पर्यन्तं परमपुरुषापेक्षया अहं सर्वथा भिन्नः इत्याकारकं परिज्ञानं न भवति। अहमेव इत्येवं रूपेण जानाति चेत्, मां विना अन्यो नास्ति इति न जानाति चेत्, मां विना अन्यः कोऽपि नास्ति, अहमेव परमपुरुषः इत्यपि जानाति चेत्, तदानीं तादृश शरणागतिभावः अपि नायाति। तं जानीयात्, तस्माच्च स्वस्य भेदमपि अवगच्छेत्। तदर्थमेव प्रथमं येषां देवादिभेदरहितज्ञानैकाकारतया सर्वेषां साम्यं प्रतिपाद्य, एते सर्वेपि जीवाः एकस्वरूपाः। कथं? ज्ञानस्वरूपेण सर्वेपि समानाः। ज्ञानं ममापि समानं, तवापि समानम्, अन्यस्यापि समानं। ये परमात्मानः वर्तन्ते देवतिर्यं मनुष्यस्थावरादिरूपेण, तेषु सर्वेष्वपि जीवेषु विद्यमानः समानः धर्मः इति चेत् ज्ञानं सर्वेषां साम्यं प्रतिपाद्य। कथं साम्यं? ज्ञानैकाकारेण साम्यं। देवशरीरेण अहं भिन्नः, मनुष्यशरीरेण अहं भिन्नः, तिर्यग्जन्तुजातशरीरेण अहं भिन्नः, तरुगुल्मादिशरीरसम्बन्धेन अहं भिन्नः,
पाषाणादि शरीर संबंधेन अहम भिन्नः परन्तु ज्ञानं तु सर्वेषां समानम् सर्वेषां जीवानां समानम् तत्तादृशं साम्यमेव सर्वप्रथमं प्रतिपादितं खलु स्वयं असंकुचित अपरिच्छिन्न निर्मल ज्ञान स्वरूपाः इमे जीवात्मानः तस्यापि स्वरूपस्य तादृश जीवात्मनः यत् ज्ञानस्वरूप रूपं वर्तते तत्तादृशस्य असंकुचित ज्ञानस्वरूपस्य जीवस्य भगवच्छेषत्वं वर्तते परमात्मशेषत्वं वर्तते परमात्मशेषत्वम् एकमेव तस्य स्वरूपम् भगवच्छेषतैकस्वरूपम् तदैकरसः स्वस्य शेषत्वमेव स्वरूपम् इति तदेव मयि विद्यमानः रसविशेषः धर्मविशेषः येन रसविशेषेण धर्मविशेषेण अहं मोक्षं प्राप्तुं शक्नोमि भगवत् शरणं प्राप्तुं शक्नोमि इति विजानाति अहं तत् शेषः तदेव मयि विद्यमानः धर्मविशेषः अतः अहं तदात्मकः भगवदात्मकः परमपुरुषः एव मम आत्मा स एव मदीय मम शरीरी अद्यावधि तु अहं शरीरी इत्येवं रूपेण ज्ञातवान् किमर्थं शरीराभिमानं परन्तु यदा च परमपुरुषस्य अनुग्रहेण ज्ञाने विकासार्थं सदवकाशः लभ्यते तदानीं स्वापेक्षया भिन्नरूपेण तं परमपुरुषं शरीरिरूपेण आत्मरूपेण शेषिरूपेण अवगच्छति स्वां शरीरं शेषम् इति च विजानाति निर्धारणमवाप्नोति मत्कृते भगवत् शेषे एव रसः रसः इति चेत् तादृशो भवति आनन्दप्रदायकः तादृश शेषतायामेव मत्कृते आनन्दः नाम मोक्षः एतादृश संसारबन्धात् विमुक्तिः यतोहि तदेव सुखम् अन्यत् सर्वमपि सुखं सदृशं दृश्यते सुखं नास्ति सुखकरमपि नास्ति अतः इमानि शास्त्राणि स्पष्टरूपेण उपपादयन्ति भगवच्छेषतैकस्वरूपतया भगवदात्मकतामपि प्रतिपाद्य इदं भगवत्स्वरूपं शेषी कथं शरीरी कथं इदं भगवत्स्वरूपं मम आत्मा कथं अहं तस्य शेषः कथं भवामि यतोहि तस्यापि स्वरूपं ज्ञानमेव यत् तदीयं यत् स्वरूपम् आत्मस्वरूपं वर्तते तत् हेय प्रत्यनीकं समस्तकल्याणगुणाकरम् समस्तकल्याणगुणाकरं तदीयं ज्ञानस्वरूपम् आत्मस्वरूपम् अतः तत् परमात्मस्वरूपं मम स्वरूपं तु
हेय प्रतिभटन् नास्ति, कल्याणगुणाकरमपि नास्ति। अतः मम तस्य च भेदः, जीवस्य परमात्मनः च भेदः। भगवत्स्वरूपञ्च हेय प्रत्यनीक कल्याणैकतानतया सकलेतर विसजातीयम्। तस्मात् इतरत् यद्यद्वर्तते चेतनं वा भवेत् अचेतनं वा भवेत् तेभ्यः सर्वेभ्यः सर्वथा विसजातीयम्। भेदज्ञानमेव तदानीं ज्ञायते शेषतैकरसत्वपरिज्ञानेन। तस्य तु कल्याणगुणाकरत्वम् अनवधिकातिशय असंख्येय कल्याणगुणाकरत्वम्। सर्वेषां कल्याणगुणानाम् अयम् आलयरूपेण विद्यमानः ईश्वरः, परमपुरुषः, परं ब्रह्म, परमात्मा, योऽयं शेषी शरीरी आत्मा समेषां सर्वेषां। तस्य शरणं, तस्य शेषत्वं, तस्य परमात्मनः शरीरम् इति खलु चिन्तयति। अतः तस्य ज्ञानम् असंकुचितं ज्ञानम्। सः स्वकीयेन संकल्पेनैव सर्वं जगत् प्रवर्तयति। स्वसंकल्प प्रवृत्त समस्त चिरचिद्वस्तु जाततया सर्वस्य आत्मभूतम्। स्वसंकल्पानुगुणमेव चिदचिद्वस्तु जातं समूहमपि प्रवर्तयति। अंडकोटि ब्रह्मांडमपि निखिलं स एव प्रवर्तयति। स्वसंकल्पेन प्रवर्तनमिति चेत् ज्ञात्वा एव कर्तव्यं। सः ज्ञात्वा एव करोति, अतः सर्वं जानाति, अतः सर्वज्ञः। अतः संकल्पानुगुणं प्रवृत्तः सन् निखिलमपि चिदचिज्जातं प्रवर्तयति। कथं प्रवर्तयति इति चेत् सर्वत्र व्याप्य विद्यमानः सर्वस्य अन्तर्यामिरूपेण आत्मरूपेण मुख्यरूपेण अवस्थितः सन् कुत्र मुख्यरूपेण अवस्थितो भवति? यत् प्रधानं स्थानं हृद्देशे अर्जुन तिष्ठति इत्याद्युक्तरीत्या तत्तादृशे मुख्ये स्थाने तस्मिन् अवस्थितः सन् समस्तमपि सहयोगरूपेण उपादाय सहयोगरूपेण विद्यमानमपि निखिलं स्वीयमेव माया प्रकृतिः तम् अवलम्ब्य उपादाय तत्तत् कर्मानुगुणं सर्वस्यापि नियमनं करोति। सर्वस्य आत्मरूपेण भवति, अतः सर्वस्य आत्मभूतं तत् परं ब्रह्मतत्त्वम् इत्यपि प्रतिपाद्य शास्त्रं साङ्गं तत्प्रापकं तदुपासनं साङ्गं। तस्य प्राप्तिः कथमिति चेत् उपासनेनैव। तस्य उपासनं करोति, तस्य ध्यानं करोति, तस्य ज्ञानं सर्वप्रथमं भवति, वेदनं भवति। तद्वेदनं कथं, तदुपासनं कथं
तदपि सांगोपांगम उपपादयति शास्त्रम्। अतः सर्वशास्त्रस्यापि साररूपेण इदं वेदान्तशास्त्रम् उपपादयति। अतः सर्वशास्त्र सारभूतमिदमर्थतत्त्वम्। अतः तदुपासनमपि सांगोपांगम् तदेव तस्य प्रापकम्। 32 ब्रह्मविद्यादिकम् निखिलमपि तत्प्रापकं शास्त्राणि प्रतिपादयन्ति। शास्त्राणि प्रतिपादयन्ति इत्युक्तत्वात् सर्वेषां शास्त्राणां हृदयरूपेण विद्यमानमिदं शास्त्रं वेदान्तशास्त्रम्। अतः तद्वेदान्तशास्त्रं वेदादारभ्य निखिलमपि शास्त्रं तस्य हृदयम् इदमेव। अतः एतादृश उपासनमार्गेण परमपुरुषस्य अनुसन्धानमार्गेण ध्यानोपासनादिना आराधनादिना तं प्राप्य तस्य शरणवरणं कृत्वा तत्प्रपत्तिं कृत्वा एव मोक्षमधिगन्तुं शक्नोति। अतः तस्य प्रपदनमेव तत्र अपेक्षितम्। अतः स एव उपायः। कृतप्रपदनस्य शरणागतस्य तस्य परमपुरुषः एव स्वयं स्वीयं रूपं साक्षात्कारं कारयित्वा स्वस्वरूप अवगमनमपि कारयित्वा तं मोक्षलोकमुन्नयति। संसारात् एतस्मात् घोरात् मोचयति। अतः तत्प्रापकम् इदं साङ्गम् उपासनमेव इति शास्त्राणि प्रतिपादयन्ति। यथोक्तम् निर्वाणमय एवायमात्मा ज्ञानमयो मलः दुःखाज्ञानमला धर्मा प्रकृतेस्तेन चात्मनः प्रकृतिसंसर्गकृतकर्ममूलत्वान् आत्मस्वरूपप्रयुक्ता धर्मा इत्यर्थः। प्राप्ता प्राप्तविवेकेन प्रकृतेरेव धर्मा इत्युक्तम्। विद्या विनयसम्पन्ने ब्राह्मणे गविहस्तिनि शुनि चैव श्वपाके च पंडिताः समदर्शिनः इति देवतिर्यं मनुष्यस्थावररूपप्रकृतिसंसृष्टस्यात्मनः स्वरूपविवेचनी बुद्धिः येषां ते पंडिताः तत्तत्प्रकृतिविशेषवियुक्तात्मयाथात्म्यज्ञानवन्तः तत्तत्रात्यन्तमिषमाकारे वर्तमानमात्मानं समानाकारं पश्यन्तीति समदर्शिनः इत्युक्तं। तदिदमाह इहैव तैर्जितः सर्गो येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः इति। निर्दोषं देवादिप्रकृतिविशेषसंसर्गरूपदोषरहितं स्वरूपेणावस्थितं सर्वम् आत्मवस्तु निर्वाणरूपज्ञानैकाकारतया सममित्यर्थः। जीवाः ज्ञानानन्दमयस्वरूपाः सर्वेपि आत्मानः समानाः इत्यपि उक्तम्।
सर्वेपि आत्मानः ज्ञानस्वरूपेण समानाः इति सर्वेषां शास्त्राणामपि हृदयम् इत्यपि उपपादितं खलु। तत्तादृशं समत्वं सर्वप्रथमम् अवगन्तव्यं। समत्वमेव योगः। तत्र शास्त्रसम्मतिः प्रमाणं किम् इति कदाचित् जिज्ञासा उदीयात्। अतः स्वतः आचार्याः स्वीये अस्मिन् प्रवचने एव स्पष्टरूपेण उपपादयन्ति। यथोक्तं शास्त्रस्य हृदयमित्युक्तं खलु। शास्त्रमेव एवं प्रतिपादितं। पश्यन्तु, निर्वाणमय एवायमात्मा ज्ञानमयोऽमलः। दुःखाज्ञानमला धर्माः प्रकृतेस्ते न चात्मनः। अयमात्मा ज्ञानमयः, अमलः, निर्वाणमयः, वासना निर्गता, किमपि नास्ति तस्मिन्। निर्वाणमयः इति चेत् आनन्दमयः इत्यर्थः। अयमात्मा आनन्दमयः। तर्हि मलादिकं दुःखादिकं अनानन्दादिकम्, अनानन्दं नाम दुःखं, तत् कस्य? तत्तु प्रकृतेः। दुःखम्, अज्ञानं, मलं, एते धर्माः प्रकृतेः। स्पष्टयति? आत्मनः न चात्मनः। एवञ्च आत्मनः स्वरूपमपि प्रतिपाद्य आत्मनि इदानीं संसारे परिदृश्यमानं दुःखं, दोषः, अज्ञानम्, एतत् सर्वं तु तस्य स्वरूपं नास्ति। तत्तु प्रकृतिसम्बन्धेन समागतम्, अनाद्यविद्या कर्मसम्बन्धेन इति तु शास्त्रमेव उपपादयति इति तत्र प्रमाणं दर्शयति। प्रकृति संसर्गकृत कर्ममूलत्वात् आत्मस्वरूप प्रयुक्ताः धर्माः प्रकृति संसर्गकृत कर्ममूलत्वात् दुःखम्, अज्ञानम्, दोषः, एते धर्माः आत्मस्वरूप प्रयुक्ताः नात्मस्वरूप प्रयुक्ताः। पश्यन्तु, न आत्मस्वरूप प्रयुक्ताः धर्माः। कुतः? प्रकृति संसर्गकृत कर्ममूलत्वात्। प्रकृति संबंधेन यत् अनाद्यविद्या संचित कर्म प्रवाहः भवति, तन्मूलत्वात् आत्मस्वरूप प्रयुक्ताः धर्माः इमे न, अपि तु प्रकृति संसर्ग प्रयुक्ताः एव इमे धर्माः। यदा च अयमात्मा शुद्धस्वरूपः भवति तदानीं ये तस्मिन् पापादिकं न भवति, दोषादिकं न भवति। यदा च प्रकृति संबंधः अधिकादधिकः भवति तावता
एतत् पापादिकं निखिलमपि सम्बद्धं भवति। लोकेपि एवमेव खलु, यावान् प्रकृतिसम्बन्धः तावत् दुःखादिकम्, यावान् प्रकृतिसम्बन्धात् विरतिः तावत् प्रमाणेन दुःखादीनामपि अल्पता न्यूनता लोकेपि वयम् आलोकयामः। 24 आवर्स मार्केट में ही खड़े रहे तो दुःखादिकम् आगच्छत्येव। यावत् अपेक्षितं तावदेव भवति तर्हि तावदेव दुःखम् अनुभोक्तव्यम्। संसारेपि एवमेव। अतः प्रकृतिसम्बन्धप्रयुक्ताः इमे इति स्पष्टरूपेण शास्त्रमेव उपपादयति। अतः यथोक्तम् इति एते सर्वेपि प्राप्त विवेकेन प्रकृतेरेव धर्माः। अस्माभिः यद् दुःखं प्राप्तं सुखं प्राप्तं तस्य विवेकं विचारं विमर्शं वयं कुर्मः चेत् तदाधारेण एतत् ज्ञायते। प्रकृतिसम्बन्धस्य आधारेणैव इदं सर्वमपि तदेव उपपादितम्। अयम् आत्मा तु निर्वाणमयः, अयम् आत्मा तु ज्ञानस्वरूपः, अयम् आत्मा तु अमलः। परन्तु दुःखम् अज्ञानम् मलादिकं ये धर्माः वर्तन्ते ते प्रकृतेरेव आत्मनः न इत्यपि स्पष्टम् उपपादयति। विधिमुखेन आत्मनः धर्मम् उपपाद्य निषेधमुखेन एते आत्मनः न इत्यपि न चात्मनः इत्येवं रूपेण शास्त्रं प्रतिपादयति। पश्यन्तु, अतः शास्त्रोक्तवचनानाम् आलोढनेनापि इदम् अस्मत्कृते स्पष्टं भवति। तद्वारा एव वयम् अयम् आत्मा शुद्धः असङ्कुचितस्वरूपः अमलः। अतः मदीयं मूलं रूपं यद्वर्तते तस्मिन् मूले रूपे एव मया भाव्यम्। तदर्थमयं संसारः त्यक्तव्यः। अयं संसारः यावान् मत्सम्बन्धे भवति तावत् ज्ञानं संकुचितं भवति, तावत् ज्ञानं मलविशिष्टं भवति, तावान् अयम् आत्मा दुःखेन आकुलः भवति इति वयं प्राप्त विवेकेनैव ज्ञातुं शक्नुमः। अतः शास्त्रमपि प्राप्त विवेकम् अस्मत्कृते प्रतिपाद्य तद्वारा इमे धर्माः प्रकृतेरेव दुःखम् अज्ञानं मलं दोषः इत्यादिकं प्रकृतेरेव न आत्मनः। अतः अयम् आत्मा नित्यम् असङ्कुचितज्ञानस्वरूपः अमरः आनन्दः अपरिच्छिन्नः। प्रकृतिसम्बन्धेनैव एतत् सर्वं भवति इति। अतः एतस्मिन् विषये सर्वेपि शास्त्रकाराः स्पष्टरूपेण उपपादयन्ति। इदं शास्त्रहृदयम्। एकस्य शास्त्रस्य न, सर्वशास्त्रहृदयम् इत्येवं रूपेण उपपादितम्। अस्तु, जीवात्मा परमपुरुषस्य परमसाम्ये वर्तते इत्येतस्मिन् विषये प्रमाणवचनं किम्? इमौ द्वावपि सहैव स्तः। परमपुरुषः एतस्य जीवस्य सकलस्यापि जातस्य आत्मा इति कथम्? तत्कथं वदति भवान्?
तत्रापि प्रमाणं दर्शयति। जीवाः सर्वेपि समानाः इत्येतस्मिन् विषये किं प्रमाणम्? जीवानां समत्वविषये समोऽयं जीवः परमपुरुषस्य निकटे वर्तते इत्येतस्मिन्नपि किं प्रमाणम्? सर्वं शास्त्रमेव प्रमाणम्। अतः सर्वशास्त्रहृदयमित्युक्तं खलु। शास्त्रहृदयत्वात् शास्त्रवचनानुगुणमेव तदीयं हृदयं दर्शनीयमिति कृत्वा यथोक्तम् इत्युक्त्वा तदीय वचनम् उद्धृत्य अस्मत्कृते समन्वयं कृत्वा दर्शयन्ति आचार्याः। सर्वप्रथमं समत्वं दर्शयति। पश्यन्तु शास्त्रं समत्वं योगमुच्यते। विद्या विनय संपन्ने ब्राह्मणे कविहस्तिनी शुनि चैव श्वपाके च पंडिताः समदर्शिनः। पंडिताः समदर्शिनः। पंडा अस्य अस्ति इति पंडितः। पंडा नाम ज्ञानम्। एकस्मिन् देशे विद्यमानाः ब्राह्मणाः एव पंडा इत्येवं रूपेण उच्यमानाः भवन्ति। ओरिस्सा प्रदेशे पंडा इति। तमिळ् भाषायामपि वदन्ति पंडारमपि। पंडा नाम ज्ञानम्। पंडा अस्य अस्ति इति पंडितः। तदपि दर्शयन्ति। पंडा नाम बुद्धिः। बुद्धिः कैदृशी बुद्धिः? स्वरूपविवेचिनी बुद्धिः। पंडा इति चेत् कस्य स्वरूपम्? आत्मनः स्वरूपं, परमात्मनः स्वरूपं, स्वात्मनः स्वरूपम् इति उभयमपि विवेचयितुं एषः समर्थः बुद्ध्या। अतः अयं पंडितः। विविच्य नीचोच्चभावादिकं सर्वमपि शरीरकृतं भोः। देव तिर्यंग मनुष्य स्थावरादि भेदादिकं निखिलमपि शरीराधारेण सर्वत्रापि आत्मस्वरूपं तु समानम्। योऽयं विद्याविनय सम्पन्नः ब्राह्मणः पंडा इत्येवं रूपेण उच्यमानः तस्मिन्नपि आत्मस्वरूपं यद्वर्तते तत् ज्ञानस्वरूपमेव। श्वपाके अपि तदेव। चंडाले अपि गवी हस्तिनी अत्यंतं बृहदाकारं शरीरं तस्यापि आत्मनः स्वरूपं तु ज्ञानमेव। शुनि श्वपाके च मनुष्ये चांडालादिष्वपि आत्मस्वरूपं तु समानम्। अतः पंडिताः समदर्शिनः। देव तिर्यंग मनुष्य स्थावरादिषु सर्वत्रापि ज्ञानस्वरूपरूपेण विद्यमानस्य जीवस्य समत्वरूपेण दर्शनं कुर्वन्ति। देवतिर्यंग इत्यादि रूपेण भेदः किं कृतः इति चेत् प्रकृतिसम्बन्धकृतः। ज्ञानस्वरूपस्य आत्मनः प्रकृति संसृष्टतया एव देवतिर्यंग मनुष्य स्थावरादि रूपेण भेदः। एतादृशी विवेचनं यस्य भवति सः पंडा। एतादृशं विवेचनं यः स्वबुद्ध्या कर्तुं शक्नोति सः पंडितः। एतादृश विवेचिनी बुद्धिः एव पंडा। देवतिर्यंग मनुष्य स्थावर रूप प्रकृति संसृष्टस्य आत्मनः स्वरूप विवेचिनी बुद्धि येषां ते पंडिताः। पंडिताः समदर्शिनः।
समं पश्यन्ति समस्य दर्शनं करोति समानाकारं पश्यन्ति अतः समदर्शिनः इत्युक्तम्। कुत्र समानाकारं पश्यन्ति? आत्मनः समानाकारं पश्यन्ति। आत्मा कुत्र वर्तते? विषमाकारे वर्तते। अत्यंत विषमाकारे वर्तमानम् आत्मानं समानाकारेण पश्यन्ति अतः समदर्शिनः। कुतः? एते याथात्म्य ज्ञानवन्तः, प्रकृति विशेष वियुक्त आत्म याथात्म्य ज्ञानवन्तः। प्रकृतिं पुरुषञ्च सम्यक् विभज्य विवेचन पुरस्सरं शास्त्र प्रमाणादि पुरस्सरमपि यथार्थरूपेण विविक्त आत्मस्वरूपम् एते जानन्ति। यथार्थरूपेण याथात्म्यज्ञानम् एतेषां कृते पंडितानां कृते वर्तते। अतः तत्र एते पंडिताः पंडावन्तः बुद्धिमन्तः विवेकिनः समान आकारं पश्यन्ति अतः समदर्शिनः इत्युक्तम्। इतोपि प्रमाणं दर्शयति। तदिदम् इदमेव अन्यत्रापि आह इहैव तैर्जितः सर्गो येषां साम्ये स्थितं मनः। संसारमण्डले एव तैः सर्गः जितः। सर्गः नाम उत्पत्तिः। उत्पत्तिरागच्छति चेत् मरणमपि आगच्छति। नाम उत्पत्तिलयरूप अयं संसारः यो वर्तते सः सर्गः तैः जितः यैः समं समे मनः अस्ति। येषां मनः समे स्थितं साम्ये स्थितं। साम्ये स्थितं समानरूपेण एतेषां सर्वेषाम् आत्मनां ज्ञानस्वरूपरूपेण अवगमने एतेषां मनः स्थितम्। अतः तैः अत्रैव संसारः जितः। नाम एते अत्रैव मोक्षस्य कृते अर्हाः। अत एव ते ज्ञानिनः पंडिताः सद्विद्याशीलाः। अतएव ते स्वापेक्षया आत्मापेक्षया तं परमपुरुषं भिन्नरूपेण जानन्ति। स च आत्मा परमात्मा यतो हि सः अमलः समस्तकल्याणगुणाकरः निर्दुष्टः सर्वज्ञः ज्ञानमेव स्वरूपम्। अहमपि ज्ञः परन्तु मदपेक्षया तदीयं ज्ञानं तु सर्वविषयकं सार्वकालिकं व्याप्य विद्यमानं भवति। निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः। तत् परं ब्रह्म सर्वमपि समानरूपेण पश्यति। अतः तत् परं ब्रह्म दोषरहितम्। अतः तस्मिन् ते स्थिताः। तस्मिन् परे ब्रह्मणि स्थिताः। निर्दुष्टं परं ब्रह्म स्वरूपं एते गुरवः आचार्याः संप्रदायबद्धाः सदाचार्याः परम्परायाम् आगताः उपदिशन्ति। अतः तेष्वपि अस्माकं बुद्धिः स्थिरं भवति। तेषु स्थिरं भवति। अतएव आदिगुरौ तस्मिन् परमपुरुषे अपि अस्माकं बुद्धिः स्थिरं भवति। अत्र सर्गोचितः इति अस्ति। सर्गोचितः इति चेत् जननमरण आम् सर्गः नाम उत्पत्तिः।
इहैव तैः जितः सर्गः अत्रैव तैः सर्गः जितः उत्पत्तिः जितः नाम तेषाम् उत्पत्तिर्नास्ति चेत् मरणमपि नास्ति मोक्षः प्राप्तः इत्यर्थः कुतः समत्वदर्शनम् आगतं खलु अतः समत्वम् आगतं निर्दुष्टं परं ब्रह्म अपि जानन्ति अतः तस्मिन् ते स्थिताः तच्छरणवर्णशीलाः अतः निर्दोषं तत् परं ब्रह्म देवादि प्रकृति विशेष संसर्ग रूप दोषरहितं निर्दोषं हि परं ब्रह्म तु निर्दोषं निर्दुष्टं कुतः दोषरहितं दोषः किमर्थं नास्ति प्रकृति सम्बन्धो नास्ति अतः प्रकृति विशेष संसर्गः अस्मत्कृते भवति सः प्रकृति विशेषे सर्वत्रापि आत्मतया वर्तते तथापि तत्कृते तत् संसर्गो नास्ति संसर्गकृत दोषः नास्ति स्वस्वरूपेण अवस्थितः सर्वम् आत्मवस्तु निर्वाण रूप ज्ञानैकाकारतया समम् सर्वम् आत्मवस्तु समत्वं योग उच्यते समं पश्यति इति चेत् आत्मवस्तु शिखिरमपि समम् इत्येवं रूपेण जानाति अतः जीवाः परमसमानाः इत्येतस्मिन् विषये शास्त्रप्रमाणम् एतादृशं वर्तते इति विद्याविनयसम्पन्ने इत्याकारकं वाक्यम् इहैव तैर्जितः सर्गः इत्यादि वाक्यं निर्दोषं हि समं ब्रह्म इत्याकारकं वाक्यं निखिलमपि प्रमाणरूपेण उपादाय अस्मत्कृते दर्शयति इत्यभिप्रायः अतः जीवानां परमसाम्यविषये प्रमाणवचनानि एतादृशानि वर्तन्ते अतः तदाधारेण निखिलमपि शास्त्रम् अस्मात्कृते एतादृशं शास्त्रहृदयं प्रकाशयति इत्यभिप्रायं वदन्ति इत्यर्थः तदग्रे एषः जीवः समः ज्ञानस्वरूपेण परन्तु एषः तच्छेषत्वस्वरूपं तदात्मत्वस्वरूपमपि भगवदात्मकत्वमपि जानाति खलु अवगच्छति खलु तर्हि तच्छेषदैकस्वरूपत्वं कुत्र प्रतिपाद्यते तत्र प्रमाणं किं तत् कथं समर्थनीयम् इत्येवं रूपेण जिज्ञासायां सत्यां वक्ति तस्य एवं भूतस्य आत्मनः इत्यादिना तदग्रिमे वर्गे आलोकयामः श्रीमते रामानुजाय नमः दास